ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतसृजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्य पूर्वां रथमद्यां हस्तिनादप्रभवतिनिमं श्रियं देवीमुपहुवये श्रीर्मा देवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारा माध्वा दलन्तीं नृपां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तमिहोपहुवये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोकदेवदुष्टामुदारां त्वां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे आदित्यवर्णे तपसा धियातो वनस्पतिस्तव वृक्षोधबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायश्च बाह्यलक्ष्मीम् उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्रिपासा महाराजोष्टामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वानिर्भरमे गृहतु गन्धद्वारां धुरान्तर्षां नित्यपुष्टाकरीषिणीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् श्रीर्मे भजतु अलक्ष्मीर्मीनस्य तु मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रीश्रियतां यशः कर्दमेव प्रजाभूता मयि सम्भव कर्दवश्रियम् वासय मे कुले मातरं पद्ममालिनीम् अपस्रजन्तु स्निग्धानि रक्षितवसने गृहे निज देवी मातरं श्रियं वासय मे कुले आद्रा पुष्करिणीं पुष्टिं निम्गला मध्यमालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आद्रायकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतद्गारो दास्योऽस्यान् विन्देयं पुरुषानहम् यस्सुचिव्रतो भूत्वा जह्यराजमन्वहं श्रीहत्पञ्चदशत्पञ्चश्रीकामास्पदतं जपेत्।